योगसूत्रेषु एतावता कालेन चतुस्त्रिंशतिः सूत्राणि व्याख्यातानि। चतुस्त्रिंशत् सूत्राणि व्याख्यातानि इदानीं प्रच्छर्दनविधारणाभ्यां वा प्राणस्य इति पूर्वतरं सूत्रम्। इदानीम् उपायान्तरप्रदर्शनोपक्षेपेण सम्प्रतिज्ञातस्य समाधेः पूर्वाङ्गं कथयति। अग्रे सम्प्रज्ञातसमाधेः पूर्वाङ्गं निरूपयति, तत्पूर्वम् उपायान्तराणि प्रदर्शयति, कथं मनसः एकाग्रता सम्भवति इति उपायान्तरप्रदर्शनपूर्वकं समाधेः पूर्वाङ्गम् एकाग्रता। समाधेः पूर्वाङ्गं नाम एकाग्रता। एकाग्रता कथं सेत्स्यति इति उपायान्तरप्रदर्शनपूर्वकम् एकाग्रतां निरूपयति। एवञ्च सोपाया एकाग्रता, उपायसहिता एकाग्रता कथं सम्भवति मनसः, चित्तस्य एकाग्रता कथं सम्भवति इति प्रदर्शयति सूत्रकारः पञ्चभिः सूत्रैः। विषयवती वा प्रवृत्तिरुत्पन्ना स्थितिनिबन्धिनी, निबन्धिनी इति सूत्रं। विषयवती वा प्रवृत्तिः उत्पन्ना स्थितिनिबन्धिनी, स्थितिनिबन्धिनी मनसः स्थितिनिबन्धनी इति योजनीयं। मनसः स्थितिः नाम स्थैर्यम्, एकस्मिन् विषये अवस्थानम् अर्थात् एकाग्रता। अत्र स्थितिशब्देन एकाग्रता उच्यते, अर्थात् मनसः स्थितिः। मनसः न सञ्चरणम् अपि तु स्थितिः, अर्थात् गतिनिवृत्तिः। मनसः गतिर्न भवति अपि तु गतिनिवृत्तिर्जायते, तेन मनः अन्यत्र न गच्छति, न सञ्चरति, अपि तु स्थिरं भवति। एवञ्च मनसः स्थितिः नाम मनसः स्थैर्यम्, एकत्र स्थिरता, सा एव एकाग्रता इत्युच्यते। एवञ्च तादृशस्थितिनिबन्धिनी भवति प्रवृत्तिः। कीदृशी प्रवृत्तिः इत्युक्ते विषयवती प्रवृत्तिः, अर्थात् विषयाः यस्याः सन्ति सा विषयवती भवति। विषयाः अस्याः वर्तन्ते इति विषयवती। मनसः प्रवृत्तिः विषयवती इत्युक्ते विषयाः के भवन्ति इत्युक्ते गन्धरूपरसस्पर्शशब्दाः, गन्धरसरूपस्पर्शशब्दाः फलानि भवन्ति, विषयाः भवन्ति। कस्य एते विषयाः फलानि भवन्ति? कस्याः प्रवृत्तेः। अर्थात् मनः यदा एकाग्रतायां प्रवर्तते तदानीं तत्र गन्धविषयं प्राप्नोति, तदानीं तत्र स्थिरं भवति। अर्थात् सूक्ष्मविषयेषु मनः स्थिरं भवति इत्युक्तं जायते। तथा हि नासाग्रे चित्तं धारयतः दिव्यगन्धसंविदुपजायते। एतत् सर्वं यदग्रे उपयुज्यते, एतत् सर्वं योगग्रन्थेषु अथवा उपासनादिषु एवं भवति इति यत् फलं प्रदर्शितं तत् अत्र उच्यते। अत्र अस्माभिः युक्त्या प्रश्नः न करणीयः, अपि तु तत्प्रयोगेण तत्साधनेन सा स्थितिः प्राप्तव्या, तत्र अस्माभिः एवं भवति वा इति द्रष्टव्यम्। एवञ्च एका मनसः
विषयांतरे विद्यमानस्य मनसः विषयांत दूरीकारेण यः नासाग्रे मनः धारयति तस्य दिव्यगंध संवित् उपजायते। संवित् नाम ज्ञान विशेष, एकाग्रतायां जायमानः ज्ञान विशेष संवित् उच्यते। दिव्यगंध संवित् अर्थात् अयं गंधः न लौकिको गंधः, लौकिकः बाह्यः गंधः नानुभूयते, अपि तु दिव्यः गंधः कश्चित् अनुभूयते। तादृश दिव्यगंध संवित् नासाग्रे चित्तं धारयित्वा यः एकाग्रतां सम्पादयति तस्य दिव्यगंधस्य संवित् उपजायते। एवमेव अग्रे तादृश एव जिह्वा अग्रे रस संवित्, ताल्वग्रे रूप संवित्, जिह्वा मध्ये स्पर्श संवित्, जिह्वा मूले शब्द संवित्। अर्थात् जिह्वा यथा नासाग्रे चित्तं धारयतः पुरुषस्य दिव्यगंधः अनुभूयते, एवं जिह्वाग्रे चित्तं धारयतः पुरुषस्य रससंविज्जायते। अर्थात् सूक्ष्म दिव्य रससंविज्जायते। ताल्वग्रे चित्तं धारयतः पुरुषस्य दिव्य रूप संविज्जायते। जिह्वा मध्ये रूपं चित्तं धारयतः पुरुषस्य स्पर्श संविज्जायते, एवं जिह्वा मूले रसं चित्तं धारयतः पुरुषस्य दिव्य शब्द संविज्जायते। तदेवं तत्तदिन्द्रियद्वारेण तत्तस्मिन् तस्मिन् विषये दिव्ये जायमाना संवित् चित्तस्य एकाग्रतायाः हेतुर्भवति। अर्थात् अन्तो गत्वा चित्तम् एकाग्रं भवेत्। तत्र आदौ यदा मनसः प्रवृत्तिः एतादृशी भवति तदानीम् एवं दिव्यगन्धानुभवः, दिव्यरसानुभवः, दिव्यरूपानुभवः, स्पर्शानुभवः, शब्दानुभवश्च भवन्ति। तदनन्तरञ्च शनैश्शनैः मनः अन्ततो गत्वा एतादृशान् विषयानपि परित्यक्त्य निर्विषया भूत्वा एकाग्रतां सम्पादयति। एवञ्च वस्तुतः बाह्येन्द्रियद्वारेण एतादृशाः विषयाः लौकिकाः बाह्याः विषयाः अस्माभिरनुभूयन्ते। वस्तुतः नासाग्रवृत्तिना इन्द्रियेण लौकिकः गन्धः अस्माभिरनुभूयते, नाम पुष्पस्य गन्धः अनुभूयते, अथवा वस्तुनः कस्यचित् वस्तुनः गन्धः, कस्तूरिकायाः गन्धः अनुभूयते। परन्तु यदा च मनः सूक्ष्मविषयं प्रविशति तदानीं दिव्यगन्धानुभवः तस्य जायते। अयं गन्धः तस्मिन् संविधि भासमानः गन्धः न लौकिकः न बाह्यः अपि तु दिव्यगन्धः इति अस्माभिः चिन्तनीयम्। अतः तत् इन्द्रियद्वारा न भवति, अपि तु मनसि एव जायते। परन्तु स्थानं किम् इत्युक्ते मनसः चित्तस्य स्थानं नासाग्रं भवति, परन्तु तत्र उत्पद्यमाना संवित् इन्द्रियद्वारा न जायते, अपि तु साक्षात् मनसः जायते। एवं तत्तदिन्द्रियद्वारेण तस्मिन् तस्मिन् विषये दिव्ये जायमाना इन्द्रियद्वारेण इत्यस्य अर्थः इन्द्रियस्थानं निमित्तीकृत्य इत्यर्थः। इन्द्रियस्थाने जायमाना संवित् चित्तस्य एकाग्रतायाः हेतुर्भवति, न तु इन्द्रियसंप्रयोगः तत्र न भवति। एवञ्च एवं क्रमेण आदौ नासाग्रे, तदनन्तरं जिह्वाग्रे, तदनन्तरं ताल्वग्रे, तदनन्तरं जिह्वा मध्ये, तदनन्तरं जिह्वा मूले च चित्तं धारयित्वा यः तत्तत्सूक्ष्मविषयान् पश्यति सः शनैश्शनैः एकाग्रतां सम्पादयति। अस्ति योगस्य फलम् इति योगिनः समाश्वसु। एवञ्च अत्र एतत् सर्वं मध्ये जायमानानि फलानि किमर्थं निर्दिष्टानि इत्युक्ते योगमार्गे प्रवर्तमानस्य पुरुषस्य अस्मिन् मार्गे गच्छति सति अहं समीचीने मार्गे अस्मि वा न वा इति कश्चित् सन्देहो यदा जायेत तदानीं एतत् भवति तत् सूचकम्। एवं जायमाने एवं रीत्या फले उत्पद्यमाने सति योगस्य मार्गे समीचीने मार्गे अहं प्रवर्ते इति तस्य मनसि स्पष्टता जायते। तदर्थम् एतादृश फलानां निर्देशः इति ज्ञातव्यं। यथा अस्माभिः यदा क्रियते तानि उच्यते, एवं शत मैल् दूरगमनात् परं तत्र एकः वृक्षः दृश्यते,
तत्र वृक्षस्य दक्षिणभागे एकं मन्दिरं दृश्यते, तन्मन्दिरे अग्रे गन्तव्यं, तदनन्तरं तदनु एका नदी दृश्यते, तत्र नद्याः वाममार्गे गच्छति सति एकः पर्वतः दृश्यते। एवं रीत्या यदा तत्र सूचकानि मार्गस्य सूचकानि उच्यन्ते तथा एकाग्रता समाधिमार्गे एतादृशफलानि उत्पद्यन्ते इति कथनेन तादृशफलानां दर्शने सति योगी तत् मार्गे सुखेन अनायासेन अथवा निस्सन्दिग्धतया प्रवर्तते इति आश्वासमुत्पादनाय एतत् सर्वं प्रतिपादितम्। एवं विधम् उपायान्तरम् एवम् अग्रे एवं प्रवृत्तिः मनसस्य मनसः जायते विषये, एवञ्च विषये प्रवृत्तिः मनसः स्थितिनिबन्धिनी भवति इति एकम्। विशोका वा ज्योतिष्मती इति अपरम्। एवञ्च विशोका वा ज्योतिष्मती प्रवृत्तिः चित्तस्य स्थितिनिबन्धिनी इति पूर्वसूत्रात् अत्र अनुवृत्तिः करणीया। एवं चित्तस्य इति शेषः, स्थितिनिबन्धिनी इति पदम्, अनन्तरं प्रवृत्तिः उत्पन्ना इति पदद्वयम्, अत्र पदत्रयम् अत्र योजनीयम्। एवञ्च विशोका वा ज्योतिष्मती प्रवृत्तिरुत्पन्ना स्थितिनिबन्धिनी इति सूत्रं जातम्। मनसः इति योजनीयम्। एवञ्च ज्योतिष्मती इत्यस्य अर्थः कः? ज्योतिश्शब्देन सात्विकः प्रकाशः उच्यते, सत्त्वमयः प्रकाशः ज्योतिश्शब्देन उच्यते। स च प्रशस्तः भूयान् अतिशयवांश्च विद्यते यस्याः सा ज्योतिष्मती। ज्योतिः अस्ति इति ज्योतिष्मती इति नास्ति, ज्योतिः इदानीं सूर्यः ज्योतिष्मान् इत्युच्यते, किं प्रकाशवान् इत्युच्यते, प्रकाशवान् प्रकाशमयः इत्युच्यते, ज्योतिष्मान् इत्युच्यते। किं ज्योतिः ईषत् तस्य तसविधे वर्तते इति कृत्वा ज्योतिष्मान् इत्युच्यते वा? यतः इदानीं कश्चित् श्रीमान् भवति, श्रीमान् इति कस्य निर्वचन अम्बानी श्रीमान् भवति, किमर्थं? तस्य सविधे अपरिमिता श्रीः अस्ति चेत् श्रीमान्। एवं ज्योतिष्पति इति कस्य विषये वचनं? यः कोऽपि ज्योतिष्मान् ज्योतिरस्ति इति ज्योतिष्मान् न भवति, अपि तु प्रशस्तः भूयान् अतिशयवान् ज्योतिः प्रकाशः यस्य सविधे वर्तते, यस्याः सविधे अस्ति सा ज्योतिष्पती प्रवृत्तिः। एवञ्च प्रकाशमयी प्रवृत्तिर्जायते। विशोका च, अर्थात् शोकः यत्र नास्ति। शोको नाम रजःपरिणामः, रजसा शोकः जायते। यदि मनसः कश्चित् शोकः जातश्चेत् रजःपरिणामः इति ज्ञातव्यम् अस्ति। एवञ्च सुखमयसत्त्वाभ्यासवशात् तत्र शोकः दूरं गच्छति, तस्मात् विशोकावस्था उत्पद्यते। एवञ्च विशोका प्रकाशमयी च चेतसः या प्रवृत्तिर्जायते। एवञ्च अन्तःकरणे यदा प्रकाशः उपजायते चित्तस्य तत्र प्रवेशेन, तत्र चित्तस्य या स्थितिर्भवति, स्थैर्यं भवति, एकाग्रता भवति, तत्र सा स्थिति सा मनसः प्रवृत्तिः, तस्य तादृशी मनसः प्रवृत्तिः, विशोका ज्योतिष्पती च मनसः या प्रवृत्तिर्जायते सा प्रवृत्तिः अग्रे स्थितिं जनयति, एकाग्रतां जनयति इति अस्माभिः ज्ञातव्यम्। एवम् अयमर्थः हृत्पद्मसम्पुटमध्ये प्रशान्तकल्लोलक्षीरोदधि प्रक्षं चित्तस्य सत्त्वं भावयतः। एवञ्च चित्तस्य सत्त्वं कथं भासते हृत्पद्मे इत्युक्ते हृत्पद्मसम्पुटमध्ये प्रशान्तकल्लोल वस्तुतः उल्लोलकल्लोलं भवति क्षीरोदधि क्षीरसागरः, उल्लोलकल्लोलः क्षीरसागरः भवति। परन्तु अत्र प्रशान्तकल्लोल, तत्र तरङ्गाः प्रशान्ताः जाताः, तादृशप्रशान्तकल्लोल क्षीरोदधि प्रख्यं तत् समानं भवति चित्तस्य सत्त्वं। तादृशसत्त्वं भावयतः पुरुषस्य प्रज्ञालोकात् सर्ववृत्तिक्षये, सर्ववृत्त्यः बाह्यवृत्तयः सर्वे बाह्यवृत्तयः सर्वाः निर्गच्छन्ति, तदानीं चेतसः तत्र स्थैर्यं जायते, एवञ्च तदानीं एकाग्रता सम्पद्यते इत्यर्थः। एवञ्च मनसः चित्तस्य हृत्पद्मे विद्यमानस्य सत्त्वगुणस्य भावनापि मनसः एकाग्रतां स्थैर्यं जनयति इति अन्यदपि उपायान्तरम् अत्र उक्तम्। उपायान्तरप्रदर्शनद्वारेण सम्प्रज्ञातसमाधेः विषयं दर्शयति, अग्रे उपायान्तरमपि दर्शयति विषयं दर्शयति। वीतरागविषयं वा चित्तं
एवञ्च मनसः स्थितिनिबन्धनमिति शेषः। वीतरागः अर्थात् बाह्यविषयाणां त्यागः, परित्यक्तविषयाभिलाषः। बाह्यविषयेषु अभिलाषः गतः यस्य भवति सः परित्यक्तविषयाभिलाषः। तस्य यच्चित्तं भवति तत्परिहृतक्लेशं जायते, तदालम्बनीकृतं चेतसः स्थितिहेतुर्भवति। एवं तत्र तादृशं चित्तं यदा भवति तदानीं मनसः स्थैर्यं प्राप्तम् इत्यर्थः। एवञ्च मनसः स्थितिनिबन्धनं भवति एतादृशं चित्तम्, अर्थात् वीतरागः, रागस्य दूरकरणम्। अभिविषयाभिलाषः यस्य दूरं भवति तस्य शनैः शनैः चित्तम् एकाग्रं भवति इति अन्यदपि उपायान्तरम् अत्र उक्तम्। एवंविधम् उपायान्तरमाः, एवञ्च अनेन किं जातं, चित्तं वीतरागविषयं भवेत्, अर्थात् राग विषयाभिलाषः न भवति एकाग्रतायां समाधेः काले इति अस्माभिः स्पष्टं ज्ञातव्यम्। एवंविधम् उपायान्तरमाः स्वप्ननिद्राज्ञानारम्भनं वा इति, स्वप्नः एका वृत्तिः, निद्रा अपरा वृत्तिः, एतयोः यज्ज्ञानं तदालम्बनं वा भवति चित्तं, तदपि उपायान्तरं भवति एकाग्रतायाः स्थैर्यस्य, चित्तस्थैर्यस्य। किं तत् इत्युक्ते, प्रत्यस्तमितबाह्येन्द्रियवृत्तेः मनोमात्रेणैव यत्र भोक्तृत्वमात्मनः सस्वप्नः। स्वप्नः कीदृशः भवति इत्युक्ते, बाह्यवृत्तयः, बाह्येन्द्रियवृत्तयः सर्वाः अपि नष्टप्रायाः, ते न सन्ति, प्रत्यस्तमिताः, अस्तमिताः, अस्तङ्गताः। केवलं मनः विद्यते, मनोमात्रेणैव यत्र आत्मनः भोक्तृत्वम्, आत्मनः भोगाः, अनुभवाः जायन्ते। स्वप्नकाले केवलं मनसः प्रवेशः, मनसः तत्र प्रवृत्तिः, बाह्येन्द्रियाणाम् उपरतिः। एवञ्च यदा च बाह्येन्द्रियाः उपरताः, प्रस्तमितबाह्यवृत्तयः, बाह्येन्द्रियवृत्तयः सर्वाः अपि प्रत्यस्तमिताः, अर्थात् अस्तङ्गताः। मनोमात्रेणैव यत्र आत्मनः भोक्तृत्वम्, अर्थात् विषयभोगः जायते, स स्वप्नः संस्कारवशात्। एवञ्च संस्कारवशात्, मनोनिष्ठसंस्कारवशात् यज्ज्ञानं, यः अनुभवः जायते, सः अनुभवः स्वप्नः, यत्र बाह्येन्द्रियवृत्तयः न सन्ति। निद्रा च पूर्वोक्तलक्षणं, तमोगुणद्वारेण सुखमयः यः अवस्थाविशेषः, स च अवस्थाविशेषः निद्रा इत्युच्यते। एवञ्च एतदालम्बनं स्वप्नालम्बनं निद्रालम्बनं वा ज्ञानम् स्वप्नालम्बनं वा निद्रावलम्बनं वा यज्ज्ञानं जायते, तज्ज्ञानम् आलम्ब्य यदि चेतः गच्छति तर्हि चेतसः अवस्थिति एकाग्रतां जनयति इत्यर्थः। किं तर्हि स्वप्नमालम्ब्य एव स्वप्नं कुरुतः अथवा निद्रां वा कुरुतः पुरुषस्य कथम् एकाग्रता जायते इति प्रश्नः जायते। अतः अत्र स्वप्न आलम्बनमात्रेण, निद्रालम्बनमात्रेण चेतसः एकाग्रता सम्भवति इति अर्थः। अपि तु स्वप्नालम्बनं यज्ज्ञानं, निद्रालम्बनं यज्ज्ञानं, तदालम्बनात्मक तत्र यदि चेतसः प्रवृत्तिः, तदानीं तादृशी स्थितिं करोति, एकाग्रतां जनयति इत्यर्थः। को विशेषः इति चेत्, तत्र स्वप्नो नाम अवस्थाविशेषः, वृत्तिविशेषः, निद्रापि वृत्तिविशेषः, स्वप्नः अपि वृत्तिः, निद्रापि वृत्तिः। तत्र स्वप्नज्ञानं नाम तत्र स्वप्न केवलं स्वप्नावस्थायाः ज्ञानम् इति अर्थः, अपि तु स्वप्नविषयस्य ज्ञानं, निद्राविषयस्य ज्ञानं। स्वप्नविषयः कः, स्वप्ने संस्कारेण जायमानाः विषयाः अस्माभिः दृश्यन्ते, अर्थात् बाह्यवृत्तौ यदा वयं नेत्राभ्यां वयं पश्यामः तत्र बाह्यरूपाणि दृश्यन्ते, बाह्यवस्तूनि दृश्यन्ते। परन्तु मनसि स्वप्नावस्थायां दृश्यमानाः पदार्थाः के भवन्ति, संस्कारविषयाः भवन्ति, ते संस्कारेण जायमानाः वासनामयाः पदार्थाः भवन्ति, न तु बाह्याः। एवञ्च तादृशसंस्कारमयान् अथवा वासनामयान् पदार्थान् आलम्ब्य यदा चेतः प्रवर्तते तदानीम् अग्रे एकाग्रतां गच्छति इत्यर्थः। एवमेव निद्रायाः विषयः कः, निद्रायां सुखं जायते,
तादृशसुखम् आलम्बनीकृत्य एवञ्च निद्रायां यत्सुखं जायते, यत्सुखं नाम बाह्यवृत्तिम् अनाश्रित्य, बाह्यविषयान् अनाश्रित्य निद्रायां किञ्चित् विशिष्टं सुखम् अनुभूयते, तच्च सुखं यद्भवति तादृशसुखानुभवः, निद्रायां यादृशसुखानुभवः तादृशसुखानुभवः ध्यानकालेपि जायते, अर्थात् एकाग्रता आरम्भकालेपि जायते, निद्रायां यत् सुखम् अनुभूयते तादृशं सुखं तत्र मनः तत्र मनः तिष्ठति, तदानीम् अपि अस्माभिः चिन्तयितुमग्रे एकाग्रता सम्भवति इति वक्तुं शक्यते। अनेन किम् उक्तं, संस्कारमयं पदार्थम् अर्थात् वासनामयं पदार्थम् आलम्ब्य निद्रासुखमपि प्राप्य, यथा निद्रासुखं यदा प्राप्नोति तदानीं वासनामयः पदार्थः तत्र न दृश्यते, वासनामये पदार्थे दृश्यमाने निद्रासुखं नोपलभ्यते, एवं निद्रा स्वप्नश्चेति पृथक् पृथक् अनुभूयते। एतद्वयमपि अस्माभिः यदा एकदा अनुभूयते, एतद्वयमपि अर्थात् स्वप्नसाप्नपदार्थः पदार्थः एवं निद्रायाः सुखम् एकस्मिन् क्षणे यदा अनुभूयते तदानीं तादृशी मनसः प्रवृत्तिः यदा जायते तदुपरि तत् तत्पश्चात् मनसः चैतन्य स्थिरता एकाग्रता जायते इति मन्तव्यम्। अनेन किमुक्तं, निद्रापि निद्रां कुर्वाणः अपि योगं न प्राप्नोति, स्वप्नं पश्यन्नपि योगं न प्राप्नोति, अपि तु स्वप्ननिद्रयोः यत्र समाहारः भवति तादृशीं स्थितिं यः प्राप्नोति तस्य चित्तं स्थैर्यम् एकाग्रतां प्राप्नोति। एतत् बहु कठिनम्, एतत् प्रयत्नेनैव प्राप्तव्यम्। एतत् केवलं स्वप्नः अपि अस्माकम् अधीने नास्ति, वयं स्वप्नं पश्यामः इति कृत्वा प्रयत्नेन वयं स्वप्नं न पश्यामः, निद्रामपि प्रयत्नपूर्वकं निद्रां न प्राप्नुमः, एवञ्च अप्रयत्नेनैव प्राप्यमाणे इमे अवस्थे एकस्मिन्नेव क्षणे स्वप्नपदार्थस्य दर्शनं, वासनामयस्य स्वप्नपदार्थस्य दर्शनं तेन सह निद्रायाः सुखम् इति अनुभूयते, तर्हि तादृशी मनसः प्रवृत्तिः एकाग्रता मनसः चित्तस्य स्थैर्यं जनयति, योगं जनयति इत्यर्थः। तादृशम् अस्माभिः केनापि नानुभूतं, तस्मात् भवद्भिः स्वप्नः अथवा निद्रा वा इति न चिन्तनीयं, तद्विलक्षणं किञ्चिदस्ति तत् समानं भवति इति दृष्ट्या सूत्रकारेण एतत् निदर्शनद्वयं दत्तं, न तु एतदेव समा निद्रा एव स्वप्नः एव इति नैव चिन्तनीयम्। तत्र मोक्षवर्णनकाले मोक्षः कीदृशः भवति, मोक्षसुखं कीदृशं, मोक्षानन्दः कीदृशः सम्पद्यते इत्यत्र उदाहरणम् उपनिषत्सु दीयते, निद्रायां यथा न किञ्चिदहम् अवेदिशं किमपि मया न ज्ञातं सुखमहम् अप्साप्सम् इति, ब्रह्मानन्दसदृशं किञ्चित् सुखं निद्रायाम् अनुभूयते इति उदाहरणम् उच्यते। तस्य अर्थः निद्रां यः यः गच्छति सहसा ब्रह्मानन्दं प्राप्तवान् इति अर्थः, अपि तु ब्रह्मानन्दः कीदृशः इति दर्शयितुम् एकं किञ्चित् निदर्शनम् इति वक्तव्यं निद्रा इति उच्यते। एवम् अत्र स्वप्नावलम्बनं निद्रावलम्बनम् इत्यनेन स्वप्ननिद्रयोः प्राप्तिमात्रेण योगः प्राप्तः इति अर्थः, अपि तु स्वप्ननिद्रयोः सदृशं किञ्चित् स्वप्ननिद्रयोः समाहाररूपं किञ्चित् यदा अनुभूयते तदानीं चेतसः स्थितिः एकाग्रता जायते इति, एवं किञ्चित् सूक्ष्ममस्ति एतत् शनैः शनैः भवद्भिः अवगन्तव्यम्। एवं नानारुचित्वात् अनारुचित्वात् प्राणिनां, प्राणिनः नानारुचयः भवन्ति, नाना मतानि भवन्ति, नानाभिप्रायाः भवन्ति, एका रुचिः सर्वस्यापि पुरुषस्य न भवति, यस्मिन् कस्मिंश्चित् वस्तुनि योगिनः श्रद्धा भवति, तत्पात् एकस्य शिवे अपरस्य विष्णु अपरस्य देव्याम् अपरस्य गणपतौ गणपतौ अपरस्य अन्यस्मिन्, एवम् एकैकस्य पुरुषस्य एकैकस्मिन् वस्तुनि श्रद्धा भवति, एकैकस्मिन् रूपे श्रद्धा भवति, एकैकस्मिन् भगवद्रूपे श्रद्धा भवति, तस्मात् तत्र इदमेकमेव योगोपयोगी, इदमेकमेव योगस्य मार्गः इति कदापि न उच्यते। तस्य ध्यानेन इष्टसिद्धिर्भवति इति प्रतिपादयितुं नानामार्गैः नानारूपैः नानावस्तुभिः श्रद्धामात्रेण योगिनः, यस्य यत्र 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 श्रद्धा भवति तत्र तत्र
मनसः स्थापनेन मनसः स्थैर्येण एकाग्रता सम्भवति प्रतिपादयितुं यथाभिमतध्यानाद्वा किमपि चिन्तितं ध्यानं करणीयं यथाभिमतध्यानाद्वा यथाभिप्रेते वस्तुनि इष्टे वस्तुनि बाह्ये चन्द्रादौ आभ्यन्तरे नाडिचक्रादौ वा चन्द्रं पश्यन् पश्यन् आकाशे विद्यमानं चन्द्रं पश्यन् ध्यानं कुर्वाणः अपि योगं प्राप्नोति आभ्यन्तरे हृदये शरीरे आभ्यन्तरे नाडिचक्रादौ अपि चित्तं संस्थाप्य यः ध्यानं करोति तस्यापि चेतः स्थिरीभवति एवञ्च बाह्य अत एव अहं कदाचित् अहं सर्वदा स्मरामि मम कश्चित् गुरुः वर्तते विनीतचैतन्यः इति आचार्यः विनीतचैतन्यः सः अधुना ट्रिपल् ऐ टि हैदराबाद् इति संस्थायां वर्तते सः ब्रह्मचारी सः सर्वदा सङ्गणकेषु विषयेषु सः प्रवृत्तः वस्तुतः वेदान्ति अहं सर्वदा कथयामि कं ब्रह्मेत्युपासीत खं ब्रह्मेत्युपासीत इति उपनिषत्सु यदुक्तं कं ब्रह्मेत्युपासीत इत्यस्य उदाहरणं विनीतचैतन्यमहाभागः किमर्थं कम् इति कम्प्यूटर् ब्रह्मेत्युपासीत कम्प्यूटर् यन्त्रमेव ब्रह्मेत्यु यः उपासते सोपि ब्रह्मानन्दं प्राप्नोति सोपि योगं प्राप्नोति एकाग्रतायाः उदाहरणं तदपि भवितुमर्हति तस्मात् कः विषयः इति नास्ति अपि तु विषय स्वस्वाभिमतविषये विषयेषु मनः स्थिरं कृत्वा यः ध्यानं करोति तस्य योगसिद्ध्यति इत्यर्थः एवं क्रमशः नानाविधान् उपायान् दर्शयति सूत्रकारः एकाग्रतायाः परन्तु अत्र एकं चिन्तनीयम् एतत् सूत्रकारेण यदुक्तम् एतावदेव इति न चिन्तनीयम् इयं पट्टिका अयं गणः आकृतिगणः एवमेव अस्माभिः स्वस्वरुच्यनुसारं स्वस्वरुच्यनुसारं नानामार्गाः योगस्य विद्यन्ते नानाविषयाः अपि सम्भवन्ति रुच्यनुसारं विषयाः ध्यानस्य सम्भवन्ति इत्यस्माभिः द्रष्टव्यं तदनुसारं योगः केनापि मार्गेण योगः सेत्स्यति ध्यानं सेत्स्यति एकाग्रता सेत्स्यति इति अस्माभिः अवगन्तव्यम् एवम् एतावता प्रबन्धेन एतावता नवचत्वारिंशत् सूत्रपर्यन्तं यद्व्याख्यातं तेन पूर्वाङ्गं समाधेः पूर्वाङ्गम् एकाग्रता तस्य नानाविषयाः नाना उपायाश्च अत्र वर्णिताः सन्ति नानामार्गाश्च वर्णिताः सन्ति इति एतावता प्रबन्धेन मया निरूपितम् ॐ शम्। धन्यवादः महोदय। प्रश्नः अस्ति वा? अस्ति वा कोऽपि प्रश्नः? नास्ति वा? अद्य किञ्चित् बहु कठिनं जातं वा? हा सत्यं महोदय। तत्र नवत्रिंशत् किल भवान् नवचत्वारिंशत् इति उक्तवान् संख्या? ऊनचत्वारिंशत्। हा अस्तु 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 तत्र अहं चिन्तवान् नवत्रिंशत् ऊनचत्वारिंशत्। अस्तु अस्तु तत्र इमे विषयाः वस्तुतः योगमार्गेण अस्माभिः अनुभवद्वारा एव प्राप्तव्याः तस्मात् अत्र एषे विषयाः ऊहामात्रं अस्माभिः अनुभूयन्ते अत्र ज्ञायन्ते ऊहामात्रेण ज्ञायन्ते एवं भवेदिति तदर्थमेव किञ्चित् कष्टम् अवगन्तुं किञ्चित् कष्टम् अवगन्तुं तथापि यथा कदाचित् वयं कस्यचित् गृहं गच्छामः गृहं गन्तुं मार्गस्य सङ्केतं पृच्छामः तदानीं यः कथयति निरूपयति मार्गं सः अत्यन्तम् अनुभवं निरूपयति मार्गं नाम एवम् अत्र अस्ति अत्र एवम् एकं चिह्नमस्ति तत्र गृहमस्ति तन् दक्षिणमार्गे एवं दृश्यते उत्तरमार्गे एवं दृश्यते इत्येवं परन्तु यः कदापि न गतवान् सः तस्य मनसि अपरोक्षं किञ्चित् ज्ञानं जायते तत्तेन किमपि सम्यक् ज्ञानभूयते यदा च सः तत्र गच्छति गत्वा तद्वृक्षं वा तद्गृहं वा तन्मन्दिरं वा पश्यति ओ तेन एवम् उक्तम् इति स्मरति तावता सः मया तर्हि सम्यक् मार्गे एव अहं चरन् अस्मि अहम् अग्रे सम्यक् लक्ष्यं प्राप्नोमि इति स्वयमेव आत्मनः एवञ्च यदा सङ्केतं शृणोति सङ्केतं शृणोति तदानीं तस्य अनुभवः न जायते केवलं परोक्षज्ञानं जायते यदा च स्वयं तन् मार्गे गच्छन् सङ्केतान् पश्यति सूचना सङ्केतान् पश्यति तदानीं सः
दृढविश्वासः भवति तस्य विश्वासः दृढः भवति ओ तर्हि अग्रे अहम् अत्र लक्ष्यं प्राप्नोमि इति चिन्तयति तदर्थम् एषः उपायः एवं वेदान्तेपि चन्द्रमार्गः एवं मोक्षमार्गाः उच्यन्ते तत्र शेषमार्गः गरुडमार्गः इति मार्गद्वयम् उच्यते एवं मार्गद्वयेन शेषमार्गेपि एवं गन्तुं शक्यते सूर्यनाडीभेदनेन एवं चन्द्रनाडीभेदनेन एवं नानामार्गाः तत्र मोक्षमार्गाः उच्यन्ते केन ज्ञातम् अस्माभिः यदि तन्मार्गाः श्रूयन्ते कोऽपि अनुभवः न जायते तन्मार्गेण अस्माभिः केनापि न गतं न दृष्टं तस्मात् परोक्षज्ञानमात्रं जायते केवलं तत्तु एवम् अस्ति इति अस्माकं सूचनामात्रम् अनुभवः न भवति अतः तत् ज्ञातव्यं केवलं धन्यवादः महोदय नमो नमः नमो नमः महोदय श्रूयते पृच्छति वा किमपि महोदय श्रूयते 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 नमो नमः महोदय अहं न जानामि कथम् एषः प्रश्नः करणीयः किन्तु तथापि प्रयत्नं करोमि यथा अत्र अष्टात्रिंशत् तमं सूत्रम् अस्ति स्वप्ननिद्रा ध्यान अवलम्बनं वा तु यदा कोऽपि ध्यानं करोति तदानीं ये विचाराः चलनचित्रवत् आगच्छति तत्र वयं न तिष्ठामः पुनः अग्रे गच्छामः एवं भवति अनन्तरं यदा ध्यानं कुर्वन्ति जनाः तदा यदा ततः बहिरागच्छन्ति तदानीम् एवं प्रतीयते यदा वयं बहु प्रगाढनिद्रां कृत्वा बहिरागतवन्तः अनन्तरम् अत्र ज्ञान अवलम्बनम् इत्युक्ते एवमपि तत्र सम्बन्धः अस्ति वा यदा वयं मनसि तत्र गुरवः वदन्ति तत्र मनसि एवं चिन्तनीयम् अहम् अकिञ्चन् अस्मि अप्रयत्न अस्मि अनिच्छ अस्मि तु एतदेव ज्ञानम् अस्ति तस्य अवलम्बनं कृत्वा ध्यानं करणीयम् एवम् अस्ति वा किमपि अत्र सम्बन्धः सर्वं प्रयासपूर्वकं वस्तुतः एवम् अस्ति निद्रा उक्तं सम्यक् निद्रासुखम् अनुभूयते अस्माभिः परन्तु सः निद्रा चेत् अप्रयासेन आगच्छति तत्र परन्तु अत्र चित्तस्य प्रवृत्तिर्जायते एवं एकस्मिन्नेव क्षणे मनसः संयमः अस्ति मनः अत्र मूढं नास्ति निद्रावस्थायां मनः मूढं भवति ध्यानावस्थायां मनः मूढं न भवति अपि तु मनः सत्त्वोद्रेकं भवति तस्मिन् क्षणे निद्रायाः सुखमपि प्राप्यते वासनामयाः पदार्थाः अपि दृश्यन्ते उभयं जायते समकालमेव सत्यं तादृश अनुभवः यस्मिन् क्षणे जातः तदानीम् अस्माभिः एवं चिन्तयितुं शक्यते अग्रे एकाग्रतायाः मनः एकाग्रं जायते एतत् फलम् एतस्य मार्गे गच्छतः पुरुषस्य एतादृशं फलं दृश्यते इति अर्थः एवञ्च अत्र प्रयासपूर्वकं किमपि न क्रियते अपि तु एवं चिन्तनं न क्रियते अहमेवम् अस्मि अहम् अस्मि इति पूर्वं यदा गच्छामः एतादृशफलानि दृश्यन्ते इति सूचना अस्तु धन्यवादः महोदय अस्तु तर्हि समापयामः अस्तु महोदय धन्यवादः